सबो नमो नमः सबो जाग्रत सबो नमो नमः शयानीभ्य आसीनीभ्य सबो नमो नमस्ते सबो धावद्भ्य सबो नमो नमः सवाभ्यः सवामदिभ्य सबो नमो नमः स्वेभ्यो सौपतिभ्य सबो नमो नमः आभ्याधिनीभ्यो विविधान्तिभ्य सबो नमो नमः औगणाभ्यधिगमादिभ्य सबो नमो नमो गणेभ्यो गणपतिभ्य सबो नमो नमः रातेभ्यो राधपतिभ्य सबो नमो नमो वृषेभ्यो वृषपतिभ्य सबो नमो नमो विरूपेभ्यो विस्वरूपेभ्य सबो नमो नमः सेनाभ्यः सेनानिभ्यः सबो नमो नमो रथेभ्यः रथेभ्यः सबो नमो नमः चतुर्भ्यः संग्रहीभ्यः सबो नमो नमो महाभ्यः अर्भकेभ्यः सबो नमः नमस्तभ्यो रथकारेभ्यः सबो नमो नमः कुलालेभ्यः कर्मारेभ्यः सबो नमो नमः निखादेभ्यः बुद्धिष्ठेभ्यः सबो नमो नमः शनिभ्यः मृगेभ्यः सबो नमो नमः सभ्यः सौपतिभ्यः सबो नमो नमः भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कवदिने च बिन्दकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो मेघष्टवाय चेखमते च नमो रस्वाय च कामनाय च नमो प्रियते च परिखीयसे च नमो वृद्धाय च सवृद्धे च नमो व्याय च प्रथमाय च नमः सवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमो ऊर्ध्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च कमलभाय च नमो जगन्याय च मुदन्याय च नमः सोध्याय च प्रतिसध्याय च नमो जम्याय च क्षेम्याय च नमः शोक्याय च वसन्याय च नमः उर्वध्याय च खल्याय च नमो वन्याय च गत्याय च नमः ध्रुवाय च प्रतिसर्वाय च नमः सुखेनाय च शरथाय च नमः सूराय च भवेदिने च नमो बिल्विने च कवचिने च नमो परमिणे च वरुधिने च नमः श्रुताय च सुरसेनाय च नमो दन्तव्याय च हनन्याय च नमो ऋणवे च भ्रमृषाय च नमो निकङ्गिणे चेकदिवते च नमस्तीर्णे भवे च विदिने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च प्रवध्याय च नमः काट्याय च नीत्याय च नमः तुल्याय च सरस्याय च नमो नादेयाय च परिसन्ताय च नमः तूत्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो वर्गाय च वक्याय च नमो वाद्याय च ऋग्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संगमे च पशुपतये च नमः उग्राय च भीमाय च नमो द्रेवधाय च दूरेवधाय च नमः अम्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः संभवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवकराय च नमः वाच्याय च वाच्याय च नमः